वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहं पंकजकुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायकाचार्यरूपेण कार्यं करोमि। अद्य भवतां कृते परिभाषेन्दुशेखरस्य द्वितीय प्रकरणं भवति बाधबीज प्रकरणं। तद्विषयक एव पाठः एतावता जातः इतः प्रागपि। अद्यापि विकरणेभ्यो नियमो बलीयान् परान्नित्यं बलवत् इति परिभाषाद्वयमधिकृत्य अध्यापयिष्यामि। एवञ्च पाठ्यांशस्य नाम विकरणेभ्यो नियमो बलीयान् परान्नित्यं बलवत् इति परिभाषाद्वय विवरणम्। अत्र मुख्यांशाः भवन्ति विकरणेभ्यो नियमो बलीयान् इति परिभाषारम्भः किमर्थः, किञ्च अस्याः परिभाषायाः ज्ञापकं, विकरणव्यवधानेपि नियमप्रवृत्तिरिति पक्षे लाघवम्, तत्र भाष्य प्रमाणानि, तत्र त्रयः पक्षाः वर्णिताः अस्यां परिभाषायां, तत्र कथमः पक्षः जायान् इति निरूपणं, तदुत्तरं पाठ्यांशत्वेन द्वितीया परिभाषा भवति प्रतिपाद्य परान्नित्यं बलवदिति। तस्याः परिभाषायाः विषयेपि नित्यशास्त्रस्य बलवत्वे किं बीजं सोदाहरणं तत्सर्वम् अस्मिन् पाठे मुख्यांशत्वेन निरूप्यते। इतः प्राक्तनपाठे भवद्भिः सकृद्गतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति परिभाषा अधीता। तया परिभाषया पूर्वपरयोः अन्यत्र चरितार्थयोः द्वयोः शास्त्रयोः एकस्मिन् लक्ष्ये युगपत् प्राप्तौ यदा परत्वात् परशास्त्रेण पूर्वशास्त्रस्य बाधः क्रियते तदा प्रसंगे सत्यपि पुनः पूर्वशास्त्रस्य प्रसक्तिः नैव भवति। तेन तिसृणाम् इत्यत्र त्रि आम् इत्यवस्थायां षष्ठी बहुवचने त्रि आम् इत्यवस्थायां त्रेस्त्रयः त्रिचतुरोः स्त्रियां तिसृचतस्रु इत्यनयोः प्राप्तयोः द्वयोः शास्त्रयोः परत्वात् तिस्रादेशे कृते तस्य स्थानिवद्भावेन त्रित्वबुद्ध्या पुनः त्रयादेशो न भवति इति प्रतिपादितं तत्परिभाषानुसारेण। एवमेव सर्वत्र यदि सकृद्गतिन्याय प्रवृत्ति स्यात् तस्याः परिभाषायाः मूलं विप्रतिषेधे परंकार्यमिति उक्तमेव आसीत्। एवञ्च सर्वत्रापि यदि पूर्वापेक्षया परमेव बलीयान् तेनैव पूर्वशास्त्रस्य बाधः क्रियते इति सर्वत्र अङ्गीकुर्मः तर्हि कश्चन दोषः आयाति एधते इत्यादि स्थले। कोऽसौ दोषः एधते इत्यादौ, कश्च तस्य परिहारः, तद्दोष परिहाराय आरब्धायाः विकरणेभ्यो नियमो बलीयान् इत्यस्याः परिभाषायाः किं ज्ञापकम्, एतत् सर्वम् अस्मिन् पाठे भवन्तः ज्ञातुं प्रभविष्यन्ति। एवमेव अपरा प्रतिपाद्यमाना परिभाषा परनित्यशास्त्रयोः युगपत् प्राप्तयोः तयोः कस्य कार्यं पूर्वं विधेयम् इत्यस्य नियामिका भवति परान्नित्यं बलवदिति। एवञ्च एतत् परिभाषाद्वयमधिकृत्य अद्यतनपाठः भविष्यति। तत्रादौ विकरणेभ्यो नियमो बलीयान् इति परिभाषायाः आवश्यकता विषयकं परिभाषा अवतरणं प्रस्तौमि। पूर्व विप्रतिषेधं विहाय तत्र भाष्ये
क्वचित् पूर्वविप्रतिषेधोऽपि स्वीक्रियते इति पूर्वपरिभाषायाम् अस्माभिः निरूपितं। तत् भवद्भिः स्मर्तव्यम्। एवञ्च पूर्वविप्रतिषेधं विहाय अन्यत्र सर्वत्रापि सकृद्गतिन्यायस्वीकाराद् एधते इत्यादौ परत्वाद् विकरणे अनुदात्तञ्ञित आत्मनेपदम् इत्यादि नियम अनुपपत्ति रूप दोषः प्रसज्यते। तदित्थम् एधवृद्धौ इत्यस्माद् धातोः वर्तमाने लट् इति लटि अनुदात्तञ्ञित आत्मनेपदम् इति सूत्रेण लस्य स्थाने आत्मनेपदे तदेकवाक्यतया तिप्तज्झि इत्यादि सूत्रेण प्रथम पुरुष एकवचन विवक्षायां तप्रत्यये तस्य तिंशित् सार्वधातुकम् इत्यनेन सार्वधातुक संज्ञायां कर्तरि शप् इति शपि शपः शित्वात् पुनः सार्वधातुक संज्ञायां एधु अ त इति जाते टितात्मनेपदानां टेरे इति सूत्रेण टेहेयत्वे एधते इति सिद्ध्यति। परन्तु अवतारिकानुसारेण लट्लकारानन्तरम् एधु ल इत्यवस्थायां तिप्तज्झि इत्यादिना सामान्य सूत्रेण विहितानां तिबादि प्रत्ययानां अनुदात्तञ्ञित आत्मनेपदमिति सूत्रेण आत्मनेपदं स्यादिति नियमः प्राप्नोति। अस्यामेव अवस्थायां कर्तरि शप् इत्यपि प्राप्नोति। यद्यत्र परत्वाद् आदौ विकरण प्रत्ययः स्यात् तर्हि तदुत्तरम् आत्मनेपद नियमस्य प्रवृत्तिर्भवितुं नार्हति। यतः धातोः इति पंचमी श्रवणात् तन्निर्दिष्टं कार्यं तदुत्तर अव्यवहिततयैव प्रवर्तते। अत्र तु शपः व्यवधानात् आत्मनेपदं न स्यात्। अनयोः तुल्यबलत्वं कथमिति निरूपयामः। नियमाविषये इत्युक्ते आत्मनेपद प्रकरणस्थ अनुदात्तञ्ञित आत्मनेपद इति सूत्रस्य अविषये आत्ममाने खश्च इति खश् प्रत्ययस्थले ताच्छिल्य वयोवचन व्यक्तिषु इति चानश् इति प्रत्ययस्थले धातोः विधीयमान विकरणस्य चारितार्थ्यम्। विकरण अविषये लिडादौ च नियमस्य चारितार्थ्यम्। यतः तत्र आर्धधातुकत्वं भवति। अनयोः एकत्र प्राप्तिस्तु एधते इत्यादौ। अनेन तुल्यबलत्वे सति परत्वादादौ विकरण प्रत्यय एव स्यात्। किंच अत्र परत्वादिति नित्यत्वादित्यस्यापि उपलक्षणम् इति ज्ञातव्यम्। यतः नियमसूत्र प्रवृत्तौ अप्रवृत्तौ च विकरणं प्राप्नोति। नियमे कृते अकृते च प्रवृत्त्या तस्य नित्यत्वम्। एवञ्च उभयता नियमसूत्रस्य बाधे विकरणस्य प्रवृत्तौ तेन व्यवधानात् आत्मनेपद विधायक नियमसूत्रस्य प्रवृत्तिनैव न भविष्यति। अतः एतादृश दोष परिहाराय परिभाषेयम् आरब्धा विकरणेभ्यो नियमो बलीयान्। परिभाषार्थस्तु स्पष्ट एव यद् विकरण प्रत्यय विधायक शास्त्रं परमपि नित्यमपि वा नियमशास्त्रं बाधित्वा पूर्वं प्रवर्तते। एतेन प्रकृते एधु ल इत्यवस्थायां प्रथमं नियमशास्त्र प्रवृत्त्या अनुदात्तञ्ञित आत्मनेपदम् इति आत्मनेपदे ततः विकरण प्रत्यये एधते इति सिद्ध्यति इति दोष परिहारश्च जातः। अधुना अस्याः परिभाषायाः किमपि ज्ञापकमस्ति वा इति विचार्यते। अस्याः परिभाषायाः ज्ञापकं भवति वृद्भ्यः स्यसनोः इति सूत्रेण से विभाषा अतंग विधानम्। विभाषा अतंग विधानम् इत्युक्ते विकल्पेन परस्मैपद विधानम् इत्यर्थः। अतएव कौमुद्यां वृतादिभ्यः परस्मैपदं वा स्यात् से शनि च इत्युक्तं वर्त्स्यति इत्याद्युदाहरणानि। तथा हि वृतधातोः लृट् शेषे च इति सूत्रेण लृट् लकारे वृत् ल इत्यवस्थायाम् अविशेषेण तिबादीनाम् अष्टादशानां प्रवृत्त्या लादेशोत्तरं
नियमात् पूर्वं परत्वात् स्य प्रत्यये तेन व्यवधाने अनुदात्तंगित आत्मनेपदम् इत्यादि नियम अप्रवर्तौ पूर्वं प्रवृत्तानाम् अष्टादशानां प्रत्ययानां तथैव अनुवर्तनात् परस्मैपद आत्मनेपद उभय सिद्ध्या स्ये विकल्पेन नाम स्य परे विकल्पेन परस्मैपद विधानं व्यर्थं स्यात् तद्व्यर्थं सत् परिभाषामिमां ज्ञापयति यत् विकरणेभ्यो नियमो बलीयान् भवति। अत्र कश्चन पूर्वपक्षी यदधुना अस्माभिः ज्ञापकत्वेन उपन्यस्तं वृद्भ्यस्य सनो इति सूत्रे से परे वृतादिभ्य परस्मैपद विधानं विकल्पेन इति तद्विघटयितुं प्रयतते। तत्र आदौ इदं जानन्तु ज्ञापकत्वम् इत्युक्ते अंशचतुष्टयेन युक्तं भवति। पुरतो वैयर्थ्यं पश्चादर्थकल्पनं स्वांशे चारितार्थ्यम् अन्यत्र फलञ्च इत्यादिभिः चतुर्भिः सोपानैः युक्तं भवति ज्ञापकम्। येषु यदि एकेनापि सोपानेन युक्तता नास्ति चेत् तस्य ज्ञापकत्वं विघटितं भवति। तत्र ज्ञापक विघटनपर शंका पूर्वपक्षिणा एवं क्रियते। पूर्वोक्तेषु चतुर्षु स्ये स्वतः परस्मैपद सिद्धौ पुनः विकल्पेन विधानं तस्य इति पुरतः वैयर्थ्यमिति आयातं। तत् प्रथमं सोपानं संगच्छते। एवमेव व्यर्थं सत् किंचिदर्थं कल्पयति कोऽसौ अर्थः विकरणेभ्यो नियमो बलीयान् इति द्वितीयमपि सोपानं युक्तमत्र। परन्तु ज्ञापनोत्तरं स्वांशे चारितार्थ्यं ज्ञापनोत्तरं स्वांशे चारितार्थ्यं वक्तव्यं खलु तन्न सिद्ध्यति। यतः प्रकृतपरिभाषया नियमस्य बलवत्वेन तत्प्रवृत्तिकाले स्यप्रत्ययपरत्वं न संभवति। तथा सति वृद्भ्यस्य सनोः इत्यनेन विधीयमानं परस्मैपदविधानं व्यर्थमेव न तु तस्य स्वांशे चारितार्थ्यं तत्र परत्र स्य विकरण अभावात् इति चेत् अत्र ज्ञापकत्व साधन पर समाधानं सिद्धान्तिना उच्यते। यावता विना अनुपपत्तिः तावत् सर्वं ज्ञाप्यम् इति न्यायेन परिभाषया साकं स्ये इत्यस्य विषयसप्तमीत्वमपि ज्ञाप्यते। एवञ्च नियमप्रवृत्तिकाले स्यप्रत्ययपरत्वासंभवेपि तद्विषयतायाः संभवात् विकरणं बाधित्वा अनुदात्तंगित इति नियमे प्राप्ते तद्बाधनार्थं विकल्पेन परस्मैपद विधानं स्वांशे चरितार्थम् इति भावः। सर्वमिदम् अनुदात्तंगित आत्मनेपदमिति सूत्रभाष्य कैयटयोः स्पष्टम्। तत्र अनुदात्तंगित इति सूत्रे भाष्ये आचार्य प्रवृत्तिर्ज्ञापयति विकरणेभ्यो नियमो बलीयान् इति यत्तर्हि अनुपसर्गाद्वा इति विभाषां शास्ति इत्यनुपसर्गाद्वेति विकल्प विधानस्य परिभाषा ज्ञापकत्वमुक्तम्। वस्तुतस्तु तस्य सूत्रस्य लिड्लिङ्गोः चारितार्थ्येन न तस्य ज्ञापकत्वं संभवति इति तच्च भाष्यं ज्ञापकदिक् प्रदर्शनपरमिति कैयटेन उक्तम्। तत्र प्रदीपे एतत्तु लिट्लिङ्गर्थः स्यात्। चक्रमे चक्राम कृम्यात क्रमशिष्टेति तस्मात् ज्ञापकदिक् प्रदर्शिता भाष्यकृता। ज्ञापकन्तु वृद्भ्यः स्यसनोरित्यत्र स्ये विकल्प विधानं परस्मैपदस्य अनया रीत्या ज्ञापकत्वं संसाधितम् एतावता। परन्तु प्रकृत परिभाषा स्वीकारे विप्रतिषेध शास्त्रस्य बाधो वक्तव्यः। यतः विप्रतिषेध शास्त्रेण परत्वाद् विकरणे प्राप्तेपि नियमशास्त्रस्य बलवत्व प्रदर्शनं प्रकारान्तरेण विप्रतिषेध शास्त्रस्य बाध एव। अपि च स्ये इत्यस्य विषयसप्तमीत्वं च स्वीकार्यमिति गौरवं स्यादस्मिन् पक्षे इति कृत्वा लाघवसम्पादनपरं पक्षान्तरं सूचयति ग्रन्थकारः। विकरण व्यवधानेपि नियम प्रवृत्ति इत्यत्र ज्ञापने लाघवम् इति द्वितीयः पक्षः।
तत्र स्ये विकल्पेन परस्मैपदविधानं विकरणव्यवधानेऽपि नियमः प्रवर्तते इति ज्ञापयति। एवञ्च लावस्थायां परत्वात् स्यविकरणप्रत्यये तेन व्यवधानेऽपि अनुदात्तञ्ञित इति नियमप्रवृत्तो वृद्ध्यस्य सनो इति विकल्पेन अतङ्विधानं स्वांशे चरितार्थम्। अत्र पक्षे स्ये इति परसप्तमी इत्येव, तेन विषयसप्तमी रूप गौरवं नास्ति पक्षेऽस्मिन्। एतत् सर्वं शदेः शितः इत्यत्र भाष्ये ध्वनितम्। अत्रार्थे शदेः शितः इति सूत्रभाष्ये ध्वननं प्रमाणं भवति। तत्र ध्वनन प्रकारं साररूपेण ज्ञास्यामः। स्यदेः शितः इति सूत्रभाष्ये स्ये विकल्पेन परस्मैपदविधानं विकरणव्यवधानेऽपि नियमः प्रवर्तते इति ज्ञापयति इति ध्वनितं। तत्र ध्वननप्रकारः शदेः शितः इति सूत्रेण षिद्भाविनः शदधातोः आत्मनेपदं विधीयते। तत् सूत्रे भाष्ये न्यविशत इति प्रयोगविषये इत्थं विचारितम्। विषधातोः लङ्लकारे नित्यत्वात् शपि ततः विकरणविशिष्टस्य अङ्गत्वे अडागमे अड्विशिष्टे धातुत्वाभावात् न्यूपसर्गात् परस्य विषधातोः अभावात् नेर्विषः इति आत्मनेपदं न प्राप्नोति इत्याशङ्क्य उपसर्ग नियमे अड्व्यवाय उपसंख्यानं कर्तव्यम् इति वार्तिकं पठितम्। वार्तिकस्य अयमर्थः उपसर्ग प्रयुक्त नियमशास्त्रस्य प्रवृत्तिः अटाव्यवहितेऽपि कर्तव्येति। तथापि शपाव्यवधानात् तिबादि प्रत्ययाः विषधातोः परत्र न सन्ति, अतः नेर्विषः इति आत्मनेपदं कथं वा स्यात्? अतः विकरणव्यवधानेऽपि नियमशास्त्र प्रवृत्तिर्भवति इति स्वीकार्यम्। अनेन भाष्येण विकरणव्यवधानेऽपि नियमः प्रवर्तते इति ज्ञापकत्वं ध्वनितम्। अधुना नियमशास्त्रस्य विधिशास्त्र एकवाक्यता संपादकः सिद्धान्तपक्षः उच्यते। अयमेव मुख्यः पक्षः। तत्र पूर्वोक्तपक्षद्वयं विहितानां नियमः इति पक्षे व्याख्यातम्, परन्तु पक्षेऽस्मिन् नाम विहितानां नियमः इति पक्षे तिप्तझि इत्यादि सामान्य शास्त्रैः विहित प्रत्ययानां प्रवृत्तिर्वक्तव्या, ततः नियमेन अन्येषां निवृत्तिः वक्तव्या इति महद्गौरवम् अतः सिद्धान्तपक्षः उपस्थाप्यते। वस्तुतः वृद्ध्यस्य सनोः इत्यस्मात् ज्ञापकात् अनुदात्तञ्ञित आत्मनेपदम् इति आत्मनेपद प्रकरणस्थानि यानि शास्त्राणि नाम तिबाधिविधायक शास्त्रेण एकवाक्यतां प्राप्य विधायकानि एव, अतः विधित्वमेव एतेषां न तु नियमत्वम्। आत्मनेपद विधायकानि यानि शास्त्राणि तानि तिप्तझि इत्यादिना विधिसूत्रेण एकवाक्यतां सम्पाद्य समुदितस्य अर्थं बोधयति। तस्मात् एतेषां नियमत्वं नास्ति, विधित्वमेव। तत्र धातोः इति विहित पंचमी तत्समानाधिकरणम् अनुदात्तञ्ञित इति विहित विशेषणमेव। अनेन वृतधातोः लृट्लकारे प्रतिपदोक्तत्वात् लावस्थायां स्यविकरणे कृतेपि तद्व्यवधाने लकारस्य स्थाने तङ् सिद्धिः, यतः लकारोऽयं धातोरेव विहितः। लडादिषु तु यत्र शबादीनां प्रसंगः तत्र शबादिभ्यः पूर्वमेव अनुदात्तञ्ञित इत्यादि नियमसूत्राणां प्रवृत्तिः। यतस्तत्र शबादि प्रवृत्तये कर्तृर्थक सार्वधातुक प्रत्ययः परत्वेन अपेक्षते, तच्च सार्वधातुकत्वं तिबादि प्रत्ययानामेव। अतः शबादि प्रवृत्तये नियमशास्त्राणां पूर्वप्रवृत्तिरत्र आवश्यकी इति मुख्यः सिद्धान्तपक्षः सः उपस्थापितः। अधुना कैयटमतरीत्या पक्षान्तरमपि प्रसंगात् अत्र उपन्यस्यते। एवञ्च सिद्धान्तपक्षे विहित पंचमी प्रयुक्त गौरवं मनसि निधाय, वस्तुतः अयमेव पक्षः जायानिति अन्ते निरूप्यते, तथापि विहित पंचमी प्रयुक्त गौरवं मनसि निधाय
दिग्योगलक्षणपञ्चम्यामपि न दोषः इति कैयटोक्तपरिहारं प्रदर्शयति। अधुना पूर्वोक्तस्थलेषु यत्र यत्र विहितपञ्चमी स्वीकृता तत्र सर्वत्रापि दिग्योगलक्षणपञ्चमी स्वीक्रियते चेदपि न दोषः। यतः तिबाद्यादेशाः लमात्रापेक्षत्वाद् अन्तरङ्गाः, स्यादिविकरणास्तु लकार विशेषापेक्षत्वाद् बहिरङ्गाः। अतः अन्तरङ्गत्वादादौ तङ् प्रत्ययाः ततः विकरण प्रत्ययाः। अत्र काचित् शङ्का उदेति। स्य विकरणस्य पूर्वप्रवृत्तेरभावे स्यपरकत्वाभावात् वृद्ध्यस्य सनोः इत्यस्य प्रवृत्तिः न स्यात्, तत्र निमित्तस्यैव अभावात्। अस्य प्रश्नस्य अस्याः शङ्कायाः समाधानम् इत्थम्। एवञ्च शङ्कामिमां मनसि निधाय ग्रन्थकारः समादधाति। अत्र पक्षे वृद्ध्यस्य सनो इति सूत्रं स्य विषये इति व्याख्येयम्। स्य विषये इत्यस्य स्य प्रत्यय विषयतायां परस्मैपदं विकल्पेन भवति इति भावः। तदुपरि पुनः शङ्का क्रियते, लकारस्थाने तिबादी प्रत्यय विधानोत्तरं तेषां परस्मैपदादि संज्ञा स्यात्, तदा परस्मैपदादि संज्ञा भावे ततः पूर्वमेव तिबादीनां विधानं कथं स्यात्। अस्याः शङ्कायाः यमाशयः यत् पूर्वं संज्ञा विधाने ततः तिबादी प्रवृत्तिः, पूर्वं संज्ञा विधानं ततः तिबादी प्रवृत्तिः, तिबादी प्रवृत्तौ सत्यां संज्ञा विधानमिति नियम्य विधान पक्षे अन्योन्याश्रय दोषः आपतति। अत्र ग्रन्थकारः इत्थं समादधाति। आत्मने पदशब्दादौ भावि संज्ञाश्रयणीया इति तत्त्वम्। नाम परस्मैपदम् आत्मनेपदम् इत्यादि शब्देषु भावि संज्ञा आश्रयकरणेन न दोषः। लकारस्थाने स एव तिबादी प्रत्ययो विधेयो यस्य अग्रे परस्मैपदम् आत्मनेपदम् इति संज्ञा भविष्यति इति अर्थतः फलितम्। अधुना इति पक्षान्तरमपि कैयटमते उपस्थाप्य प्रकरणस्य नाम आत्मनेपद प्रकरणस्य नियामकत्वम् इति आद्यपक्षे किञ्चित् अस्वारस्यं प्रकट्यते। अत्र निरूपयति पक्षेऽस्मिन् तिबादी विधायक शास्त्रस्य नियमशास्त्राणाञ्च भिन्नवाक्यता वर्तते, अतएव विहितानां नियमो भवति। अस्य पक्षस्य उपपादनं विस्तरेण किञ्चित् क्रियते। भिन्न वाक्यताम् आश्रित्यैव तिप्तस्झि इत्यादि सामान्य शास्त्रेण विहितानां प्रत्ययानाम् अनुदात्तन्यत आत्मनेपदम् इत्यादि नियमशास्त्रैः नियमो भवति। तिप्तस्झि इत्यादि शास्त्रेण अष्टादशानां प्रत्ययानाम् उत्पत्तौ ततः प्रकरणस्य नियामकत्वेन जातानां केषाञ्चित् प्रत्ययानां निवृत्तिरङ्गीकार्या। यथा षड्भ्यो लुक् इति सूत्रेण विहित लुक तत्तत् प्रत्ययानां लुक् क्रियते। यद्येवं तर्हि भुक्तवन्तं प्रति मा भुङ्क्ताः इति ब्रूयात् किं तेन कृतं स्यात् इति न्यायविरोधः। इति न्यायविरोधः भवति इति तु न शङ्क्यम्। यतः तस्य न्यायस्य अत्रापि शास्त्रे आश्रयणे नियमलुगादिशास्त्राणां वैयर्थ्यं स्यात्। तद्धि जातेषु तिङ् प्रत्ययेषु यदि परस्मैपद प्रत्ययानां निवृत्तिः नैव क्रियते चेत् आत्मनेपद विधानमेव व्यर्थम् इति भावः। एवञ्च एतादृशस्थलेषु भुक्तवन्तं न्यायः नाश्रीयते। ध्वनितमिदं स्थाने अन्तरतमः इति सूत्रे भाष्ये उक्तञ्च तत्र अन्तरतमा आदेशा जातानामन्येषाम् आदेशानां निवर्तका भवन्ति इति। एवमेव यदा शास्त्रस्य निवृत्तिः क्रियते इत्यादिकं वैयर्थ्यं यदा आशङ्कितं तत्र शास्त्रानर्थक्यं तु अस्माभिः आपादयितुं नैव शक्यते। तत् कथयति शास्त्रानर्थक्यं तु वृद्धिरादेश इति सूत्रे भाष्ये निराकृतं भाष्यकृता। तदुक्तं तत्र दर्भपवित्रपाणिराचार्यः
प्राङ्मुखः शुचौ देशे उपविश्य महता प्रयत्नेन सूत्राणि प्रणयति स्म तत्र वर्णेनाप्यनर्थकेन न भवितव्यं किं पुनर्यथा सूत्रेण वर्णेनापि अनर्थकेन न भवितव्यं यत्र एकोऽपि वर्णः यदि अनर्थकः नास्ति चेत् किं पुनर्यथा सूत्रेण इति कृत्वा शास्त्र अनर्थक्य प्रसंग एव निराकृतः भाष्यकृता। अत्र प्रश्नः क्रियते अस्मिन् पक्षे मध्ये विहितानां नियमपक्षे एकस्याः प्रकृतेः परस्य एकस्य लकारस्य युगपत् अष्टादशानाम् आदेशानाम् असंभवात् तेषाम् उत्पत्तिरेव न भवति कथं जातानां नियमेन निवृत्तिरिति संगच्छते इति चेत् अत्र उत्तरं प्रकृति प्रत्यययोः प्रत्ययस्य प्रधानत्वेन तदनुरोधेन यावन्तः प्रत्ययाः सामान्य शास्त्रेण विहिताः तावत् प्रकृतीनां कल्पनया सामान्य शास्त्रेण उत्पत्तेः निर्वाहः कार्यः। नियमशास्त्रेण प्रत्यय निवृत्तौ प्रकृतेरपि निवृत्तिः वक्तव्या इति भावः। एतदेव निरूपितं कैयटेन स्वरूपसूत्र भाष्ये प्रदीपे एवं प्रकृतयोपि बह्व्यः स्युः इति भाष्य व्याख्याने एकैकस्य अपत्यस्य प्रकृत्यर्थेन योगात् प्रधान भेदे च गुणाभ्यावृत्या गार्ग्य शब्दानामेव एकशेषः क्रियते इत्यर्थः इत्याह कैयटः। तत्रैव उद्योते प्रातिपदिकोद्देशेन तद्विधानात् प्रातिपदिकार्थस्य तत्र विशेषणत्वात् गुणता किंच एकस्मादनेकेषां परत्वा संभवः इति भावः इति नागेशः उद्योते। इत्यनेन कैयटेन स्पष्टं यत् प्रत्ययस्य प्राधान्यतया तदनुरोधेन प्रकृतेरपि भेदं परिकल्प्य यावन्तः प्रत्ययाः तावत्यः प्रकृतयः इत्यतः युगपद अष्टादशानां प्रत्ययानाम् एकस्याः प्रकृतेः प्रवृत्ति विषयका आशंका निरस्ता। अत्र अन्ते प्रतिपादितेषु त्रिषु पक्षेषु कथमः ज्यायानिति संग्रहेण उच्यते। तदित्थम् अनुदात्तञ्ञित आत्मनेपदम् इत्यादि प्रकरणस्य नियामकत्व विधायकत्व पक्षयोः आद्यपक्षे भिन्नवाक्यत्वं प्रत्ययभेदेन प्रकृतिभेदकल्पना नियमेन प्रत्ययनिवृत्तौ प्रकृतिनिवृत्ति कल्पना इति महद्गौरवम्। विधिशास्त्रेण वाक्येकवाक्यता अन्वयेन विधायकत्वमिति द्वितीयपक्षे लाघवात् द्वितीयपक्षे एव ज्यायान्। तत्रापि लादेशात् पूर्वमेव स्यादीनां प्रवृत्तेः भाष्यारूढत्वेन धातोरित्यस्य विहित पंचमीत्वम् आश्रयणीयम् न तु कैयटरीत्या अंतरंगत्वात् पूर्वं लादेशाः इति धातोरित्यस्य दिग्योगलक्षण पंचमीत्वम् इत्यनया रीत्या सत्सु त्रिषु पक्षेषु सिद्धान्तत्वेन अभिमतः द्वितीयः पक्षः एव ज्यायानिति निरूपण पुरस्सरं परिभाषायाः अस्याः विषयः समाप्तः। अधुना पाठ्यांशत्वेन द्वितीया परिभाषा आरभ्यते परान्नित्यं बलवतिति। अस्याः अवतरणं पूर्वपर नित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः इति परिभाषायाः घटकतया अस्याः प्रस्तावः पूर्वं कृतम् आसीत्। अधुना पूर्वपर शास्त्रापेक्षया नित्यशास्त्रस्य बलवत्वे किं बीजमिति निरूपणं सोदाहरणं क्रियते। परान्नित्यं बलवत् इति परिभाषा स्वरूपम्। परशास्त्रापेक्षया नित्यशास्त्रं बलवत् भवति। तत्र हेतुः कृताकृत प्रसंगित्वम्। एवञ्च परान्नित्यं बलवत् कृताकृत प्रसंगित्वादिति अनुमानाकारोपि कल्पयितुं शक्यः। परशास्त्रावधिके पूर्वत्व विशिष्ट नित्यशास्त्रे बलवत्वं साध्यते कृताकृत प्रसंगी रूप हेतुना। कृते अकृते च यस्य शास्त्रस्य प्रसंगः तन्नित्यम् इत्युच्यते। अत्र काचित् शंका। यदि नित्यशास्त्रम् उत्सर्गः बहिरंगो वा स्यात् अनित्यशास्त्रं तु तदपेक्षया अपवादः अंतरंगो वा स्यात् तदा
नित्यशास्त्रेण अनित्यस्य बाधः कथं वा भवितुमर्हति इति चेत् अत्र समाधानमुच्यते। अनित्यशास्त्रम् इत्यत्र अपवाद अंतरंग भिन्नत्वम् इत्यनेन विशेषणीयम्, तथा च अपवाद अंतरंग शास्त्र भिन्न अनित्यस्य शास्त्रस्य नित्यशास्त्रेण बलवत्वात् बाधः भविष्यति इति। सम्प्रति नित्यशास्त्रस्य बलवत्वे किं बीजम् तन्निरूप्यते। तत्र अक्लप्ताभावकस्य अभावकल्पनापेक्षया क्लप्ताभावकस्यैव तदभावकल्पनम् उचितम् इति नित्यस्य बलवत्वे बीजम्। अस्य अयं भावः। अत्र अनित्यशास्त्रस्य नाम परशास्त्रस्य अभावः क्लप्तः सिद्धः वर्तते। यतः नित्यशास्त्रस्य यदि प्रवृत्ति स्यात् तर्हि परशास्त्रस्य प्रवृत्तेः अवकाशः नास्ति। अपरत्र नित्यशास्त्रस्य तु अभावः अक्लुप्तः अप्रसिद्धः। यतः परशास्त्रस्य पूर्वं प्रवृत्तौ अप्रवृत्तौ च तस्य प्रसक्तिरस्ति एव। तेन यस्य अभावः असिद्धः तस्य अभावकल्पनापेक्षया यस्य अभावः सिद्धः तस्यैव अभावकल्पनम् उचितमिति भावः इति आशयः। एतदेव च नित्यशास्त्रस्य बलवत्वे बीजम्। तस्मादेव कृताकृत प्रसंगी नित्यं तद्विपरीतम् अनित्यम् इत्युच्यते। परान्नित्यस्य बलवत्वस्य उदाहरणं भवति तुदति इत्यादि। अतएव अत्र परादपि गुणान् नित्यत्वात् शप्रत्ययादिर्भवति। तत् सर्वं प्रक्रिया इतोपि स्पष्टं ज्ञास्यते। तुदति इत्यस्य प्रक्रिया इत्थं भवति। तुद धातोः परस्मैपदे वर्तमाने लट् इति सूत्रेण लट् लकारे तिप्तझि सिप्तस्थ इत्यादि सूत्रेण प्रथम पुरुष एकवचन विवक्षायां तिप्रत्यये अनुबंधलोपे तिंशित् सार्वधातुकमिति सूत्रेण तिङः सार्वधातुक संज्ञायां तुद् ति इति दशायां तुदादिभ्यः शः इति शविकरण प्रत्ययः पुगंत लघुपदस्य च इति लघुपद गुणश्च युगपत् प्राप्नुतः। तत्र लघुपद गुणः यद्यपि परः तथापि लघुपद गुणे कृते अकृते च शप्रत्ययः प्रवर्तते, अतः सः नित्यः। शप्रत्यये कृते तु लघुपद गुणो न प्रवर्तते। शप्रत्ययस्य सार्वधातुकमपि तिति सूत्रेण अपित् सार्वधातुकत्वात् नित्वात् तस्मिन् परे किङिति च इति गुणनिषेधात्। तस्मात् परमपि लघुपद गुणं बाधित्वा नित्यत्वात् पूर्वं शप्रत्ययो भवति। ततः अनुबंधलोपे तुद् ति इति जाते लघुपद गुणे प्राप्ते तस्य शे परे शप्रत्ययस्य अपित् सार्वधातुकत्वात् ज्ञत्वात् तस्मिन् परे किङिति च इति गुणनिषेधात् तुदति इति सिद्ध्यति। एतावता प्रबन्धेन पाठेऽस्मिन् द्वे परिभाषे व्याख्याते। सम्प्रति संपूर्ण पाठ्यांशस्य संग्रहः उच्यते। विकरणेभ्यो नियमो बलीयान् परान्नित्यं बलवतिति परिभाषाद्वयमत्र अस्माभिः अधीतम्। तत्र पूर्वविप्रतिषेध स्थलं विहाय अन्यत्र सर्वत्र परस्य बलवत्वाङ्गीकारे सकृद्गति न्यायेन बाधितस्य पुनः प्रसंगाभावात् एधते इत्यादौ परत्वाद् विकरणे अनुदात्तङ्गित आत्मनेपदम् इति नियमसूत्रस्य प्रवृत्तिः न स्यात्। अतः परिभाषेयम् आरब्धा विकरणेभ्यो नियमो बलीयान्। तेन विकरणशास्त्रस्य परत्वेपि नित्यशास्त्रेण तस्य बाधात् पूर्वोक्तदोष परिहारः कृतः। तदुत्तरं परिभाषायाः ज्ञापकं किम् इति विचारितं। तद्धि वृद्भ्यस्य सनोः इति से विभाषा अतं विधानम्। ततः विकरण व्यवधानेपि नियम प्रवृत्तिरिति ज्ञापने लाघवम्। अत्रार्थे शदेशितः इति सूत्रभाष्य ध्वननं प्रमाणम् इति भाष्योद्धरणम्। नियमशास्त्रस्य विधिशास्त्रे एकवाक्यता संपादक सिद्धांत पक्षः। ततः कश्चन कैयटानुसारी पक्षान्तरम्।
प्रकरणस्य नियामकत्वम् इत्याद्य पक्षे अस्वारस्य प्रकटनं तत्र त्रिष्वपि द्वितीयः पक्षः जायानिति निरूपणोत्तरं पाठ्यांशत्वेन परान्नित्यं बलवतिति द्वितीयायाः परिभाषायाः अवतारिकया उपस्थापनं कृत्वा नित्यशास्त्रस्य बलवत्वे किं बीजं तत्र कृताकृत प्रसंगित्वं नित्यत्वं तद्विपरीतम् अनित्यम् इत्यादिकम् उक्त्वा यस्य शास्त्रस्य अभावः क्लुप्तः तस्यैव बाधः उचितः इत्येतत् सर्वं विस्तरेण प्रतिपादितम्। अनया रीत्या समाप्तोऽयं पाठः। शुभं भवतु।